नमस्कारः। प्रस्तूयमाणे अस्मिन् पाठविवरणे ज्योतिषगणितस्य यः ग्रहलाघवकरणग्रन्थः वर्तते तस्य ग्रन्थस्य इदानीम् 11 पाठः इदानीम् अस्मिन् कालांशे वयं पठामः। अस्य पाठस्य शीर्षकः पञ्चाङ्गसाधनम्। पंचानाम् अंगानां समाहारः इति पंचाङ्गम्। केचते तिथि वार नक्षत्र योग कर्म इत्येतानि पंच अंगानि भवन्ति। अस्मिन् कालांशे एतेषामेव पंच अंगानां कथं साधनं क्रियते, किम् एतस्य स्वरूपं वर्तते, किम् एतेषां महत्त्वं वर्तते इत्येतद् सर्वमपि वयं ग्रहलाघवीयविधिना अत्र अस्मिन् कालांशे पठिष्यामः। अतः एतस्य पाठस्य उद्देश्येषु पञ्चाङ्गज्ञानं सरलतया भवन्तः ज्ञास्यते। किं वा ग्रहलाघवीयविधिना पंचांगसाधने भवन्तः दक्षाः भविष्यन्ति। किम् अस्य पंचांगस्य किं महत्त्वं किं स्वरूपम् इति भवन्तः अत्र ज्ञास्यन्ते। पंचांगसाधने भवतां नैपुण्यता आगमिष्यति। अतः इदानीम् अहम् एतस्य पंचांग यः विषयः वर्तते एतस्य परिचयम् एकवारं प्रस्तौमि भवतां पुरतः। तावत् भवन्तः पश्यन्तु ध्यानेन। विश्वे समस्तचराचरप्राणिनां सकलमपि कृत्यं कालाभिभूतं वर्तते। ज्योतिषाणां ग्रह नक्षत्रतारादीनां प्रबोधजनकं शास्त्रमिदं ज्योतिषं शास्त्रं। तत्तु काल विधायकत्वेन कालविद्यापि मन्यते आर्यैः। कालान्तर्गताः सर्वेऽपि विषयाः चराचरव्यक्ताः विश्वविस्तारस्तद् अवगमनात्मकत्वेन प्रयोगात्मकानि शास्त्राणि च समागच्छन्ति। परञ्च अस्य ज्योतिषशास्त्रेण अधुना त्रिसंगन्धात्मकं दिग्देशकालविधायकं तत्प्रभावनिरूपकं शास्त्रं हि मन्यन्ते। कालशास्त्रीयम् अध्ययनं विना कालसापेक्षिक वैदिक यज्ञ संपादनं तु दिग्देशकालानुरोधेन च प्रत्यक्ष विधानमपि न संभवति। अतः एतस्मादेव वेदांगज्योतिषे लब्धाचारेण उक्तम्। वेदास्तावत् यज्ञ कर्म प्रवृत्ताः कालान् पूर्वा विहिताश्च यज्ञा तस्मात् इदं काल विधान शास्त्रम् जो ज्योतिषं वेति स वेद यज्ञ। अर्थात न केवलं वेद विहिता यज्ञादयः अपितु वेदात् अतिरिक्ताः अन्ये व्यवहारिक पक्षाः अपि कालाधीनाः भवन्ति। यथा आजन्म मृत्यु पर्यंत संस्काराणां स्मार्त क्रिया व्रत उपवासादीनां निर्धारणं नियतानीव कालेन अयन मास पक्ष तिथि वार नक्षत्र योग करण राशि लग्नादि वशाद् भवति। पुनः एतेषु अपि कार्येषु काल निर्धारण भूत अव्यवेषु मुख्यानि तिथि वार नक्षत्र योग करणानि इति यत्र शाकल्येन प्रतिपादितानि भवन्ति तदैव पंचांगम्। अर्थात् पंचानाम् अंगानां समाहारः पंचांगम् इति भवति। नूनं कालज्ञानार्थं पंचांगानां निर्माणं भवति। विदितं चरमिदं यत् पंचांगानां तिथि वार
नक्षत्र योग करणानामेव समवायः पंचांगम इति कथ्यते। एतस्य महत्त्वं सर्वेषु अपि पंचांगेषु विशदेन निरूपितं वर्तते। तद्यथा पश्यन्तु भवन्तः श्लोकम्। तिथि वारं च नक्षत्रं योगः करणमेव च पंचांगस्य फलं श्रुत्वा गंगास्नान फलं लभेत्। जानाति काले पंचांगम तस्य पापं न विद्यते। तिथिस्तुष्यमाप्नोति वारादिश्य वर्धनम्। नक्षत्राधरते पापं योगात् रोग निवारणम्। करणात् कार्य सिद्धि स्यात् पंचांग फलमुच्यते। पंचांगे पंच अंगानि प्रधानानि। वस्तुतः भारतवर्षे अस्मिन् पंचांग निर्माणस्य परंपरा त्रिपक्षोपरि आधारिता वर्तते। तत्र सौरपक्षः, आर्षपक्षः, रामपक्षश्च। पुनः अस्य पंचांगस्य महत्त्वं संवत्सर सारावल्याम् इदमेव निरूपितं वर्तते। किमिति लक्ष्मी स्यात् अचला तिथि श्रवणतो वारा तथा युश्चिरम्। नक्षत्रं कृतपापतापशमनम् योगो वियोगापः। सर्वाभीष्टकरं तथैव करणम् पंचांगमेव स्फुटम्। श्रोतव्यं गणनात् प्रतिदिनम् श्रेयस्करं सिद्धिदम्। अत्र पंचांगस्य अंगभूतानां तिथ्यादीनां परिचयः इदानीं मया पृथक् पृथक् रूपेण भवतां पुरतः उपस्थाप्यते। भवन्तः क्रमशः एकैकशं पश्यन्तु। आदौ तिथिः। तत्र एकस्मिन् चन्द्रमासे तिथियस्त्रिंशत् शुक्लकृष्णपक्षयोः क्रमेण प्रतिपदातः पूर्णिमान्तं यावच्च सिद्धांत ज्योतिष दृष्ट्या रविचंद्रयोः गत्यन्तरांशैः द्वादशभिः एका तिथिर्भवति। अमान्तकालिकौ रविचंद्रौ राशिचक्रे राश्यादिभिः तुल्यौ स्याताम्। अतो अमान्ताद् द्वितीय अमान्त अवधि रविरेन्दोः अंतरांशाः भगणांशाः। तावत् तिथ्यस्त्रिंशत्। अतः प्रतितिथि अर्केन्दुरन्तरांशाः 12 अंशमिता भवन्ति। प्रतिपदतिथितः पूर्णिमा अमावस्या पर्यन्तं 15 तिथयः भवन्ति। एवं वारः इदानीं द्वितीयः वारः। तत्र जानन्ति भवन्तः रव्यादितः शनिपर्यन्तं 7 वाराः भवन्ति। ते च वाराः आकाशस्थ सप्त ज्योतिषपिण्डानां क्रमेण नाम कक्षाक्रमेण होराभ्रमणवशात् भवन्ति। सिद्धान्तोक्तेन मंदार मरीज्य भूपुत्र सूर्य शुक्रेन्दुजन्दवः कक्षाक्रमे मंदाद्दः क्रमेण स्युः चतुर्था दिवसाधिपः। अनया रीत्या चतुर्थश्चतुर्थो ग्रहो वासरेश्वरो भवति। एकस्मिन् अहोरात्रे 6 घटिका भवन्ति। अतः अहोरात्रे 24 संख्यकाः होराः सिद्ध्यन्ति। इदानीं नक्षत्रम्। तत्र नक्षत्रं नाम नक्षरति इति नक्षत्रम्। क्षरति नाम अत्र न चलति इति। अतः एतेन सुस्पष्टं यत् नक्षत्राणां स्थितिः स्थिरा भवति। पुनः नक्षत्राणि अश्विनी इत्यादितः प्रारम्भः रेवती पर्यन्तं 27 संख्यकानि भवन्ति। तत्र मेषादिबिन्दुतः चक्रकलाः तत्र कलात्मकस्य क्रान्तिवृत्तस्य तुल्याः 27 भागा एव क्रमेण अश्विनी इत्यादि नक्षत्राणि भवन्ति। अथ
यदा सप्तविंशति नक्षत्रेषु चक्रकलाः तदा एक नक्षत्रे कियन्मानम् इति एकस्य नक्षत्रस्य भोगकलाः भवन्ति। तर्हि एक नक्षत्र भोगकलाः अस्माकं समीपे 800 तुल्याः भवन्ति। 800 तुल्यकलाः किं वा 13 अंशाः 20 कलाश्च। एवं प्रकारेण योगः। तत्र योगो अपि द्विविधं भवति, चरः स्थिरश्च। स्थिरयोग आनन्दादयो दिवसाधारेण विहित नक्षत्रादिष्ट नक्षत्रं यावत् गणना सिद्ध्यति। एते योगाः 28 संख्यकाः भवन्ति। परन्तु सूर्यचन्द्रयोः परस्पर सम्बद्धत्वात् पञ्चाङ्गेषु एतेषाम् आनन्दादियोगानां गणना नैव भवति। तत्र पञ्चाङ्गेषु विहित योगाः नाम विष्कुम्भादयः 27 संख्यकाः भवन्ति। सौरोक्त्या सूर्यचन्द्रयोः योगस्य अन्वर्थकं नाम योगः। अर्थात् सूर्यचन्द्रयोः योगो यदा 800 कला तुल्यो भवति तदा एकः योगो जायते। एवं एकस्मिन् राशिचक्रे विष्कुम्भादयाः योगाः 27 संख्यकाः भवन्ति। इदानीं करणम्। करणं नाम तिथ्यर्थं करणम्। तिथिर् यद् घट्यादिमानं भवति तद् अर्धमितं मानकं करणं भवति। नाम एकस्मिन् तिथौ द्वयोः करणयोः सत्ता भवति। तत्र करणमपि द्विविधं भवति। केन मानेन इति स्थिर भेदेन चर भेदेन स्थिर भेदेन द्विविधं भवति। परञ्च एतयोः द्वयोः नाम चरकरण स्थिरकरण उभयोः अपि गणना पञ्चाङ्गेषु भवति। सूर्यचन्द्रमाभ्यां सम्बन्धात् तत्र सप्त संख्यकानि चरकरणानि 4 च स्थिरकरणानि भवन्ति। तत्र शकुनि नाग चतुष्पाद किस्तुघ्न इति स्थिरकरणानि भवन्ति। एतेषां क्रमशः तत्र कः क्रमः इति प्रतिपादयामि। कृष्णपक्ष चतुर्दशी तिथितः उत्तरार्ध भागे शकुनि करणः भवति। पुनः अमावास्यायाः प्रथमे पूर्वार्ध भागे नागनामकरण, उत्तरार्ध भागे च चतुष्पद नामक करणः भवति। पुनः शुक्लपक्षस्य प्रतिपदायाः पूर्वार्ध भागे किस्तुघ्न नाम करणः भवति। एतेषां सर्वेषां करणानां तिथिदलमिदमानात् एकस्मिन् मासे 30 तिथ्यात्मिकाभिः घटिकाभिः करणैर्भाव्यम्। परञ्च तेषु 4 स्थिराणि, अतः तदा 56 अवशिष्टानि भवन्ति। तेषु जलकरणानि 7, अतः 8 वारम् एकं जलकरणं परिभ्रमति। भवादीनां सप्तकरणानां मासे 8 वारं भ्रमणत्वात् तेषां चलसंज्ञा कृता अस्ति। पञ्चाङ्गस्य आयन प्रक्रिया ग्रहलाघवकारेण ज्योतिर्विदेन गणेशदैवज्ञेन स्फुटतया सरलतया च प्रदत्ता अस्ति। येन यस्य साहाय्यं स्वीकृत्य अस्माभिः पञ्चाङ्गसाधनं क्रियते। अत्र तावत् ग्रहलाघवीय साधने पंचांग साधनस्य का वा प्रक्रिया प्रदत्ता अस्ति ताम् एकवारं श्लोक माध्यमेन अपि पश्यामः। भक्ता व्यर्क विधुर्लवा यमकुभिर् याता तिथिः स्यात् फलम् शेषं यातमिदं हरात प्रपितं भोग्यं विलिप्तास्तयोः भुक्त्यो अन्तर्भाजिताश्च घटिका यात्येष्यकः स्युक्रमात् पूर्वार्धे करणं बवादगततिथिर्दग्निर्तष्टा भवेत्
तत्सैकं त्वपरे तलेत अथ शकुनेः स्यो कृष्ण भूतोत्तरा दर्धा च विधोश्च सार्कसितगो लिप्ता खकाष्टोद्धृता याते स्तोभयुतिक्रमात् गगन स्निग्ने गतश्योत्तयो रिन्दोर्भुक्तिहृते जवैक्यविहृते यातेश्च नाड्यः क्रमा। अत्र ग्रहलाघवाकारेण अस्य पञ्चाङ्गसाधनस्य विधिः तत्र निरूपिता अस्ति। व्यर्कविधोः नाम रविरहितचन्द्रस्य लवाः नाम अंशाः यमकोभिः द्वादशभिः भक्ताः फलं यद लब्धिः याता सा गता तिथि स्यात्। तस्यापि शेषं यद भवति तद यातं गतसंज्ञं स्यात्। इदं शेषं हरात् नाम द्वादशतः रहितं भोग्यं नाम गम्यं भवेत्। तयोः गतगम्योः विलिप्ताः नाम विकलाः भुक्त्यो सूर्यचंद्रगत्योः अंतर्भाजिताः विश्लेषेण भक्ताः क्रमात् क्रमेण यतेशकाः इष्टतिथिगतगम्याः घटिकाः घटेयाः स्युः भवन्ति। द्विग्नो नाम द्वाभ्यां गुणिता गततिथि संख्या अद्रितष्टा नाम सप्तभिर्हृता पूर्वार्धे इष्टतिथिर्पूर्वभागे भवात् भवनाम्नः करणात् करणं भवति। अथ अनन्तरं कृष्णभूतोत्तरार्धात् कृष्णपक्षचतुर्दशी तिथ्युत्तरभागात् शकुनेः शकुनीकरणतः करणानि शिराणि स्युः। अथ अनन्तरं विधोः चन्द्रस्य सार्कसितगोः सूर्यचन्द्रयोगस्य च लिप्ताः कलाः खकाष्टोद्धृताः नाम अष्टशतभाजिताः याते वयतीते भायुति नक्षत्रयोगाख्यौ स्तः भवतः। चन्द्रस्य कला अष्टशतभक्ता नक्षत्राणि भवन्ति। सूर्यचन्द्रमसो योगकला अष्टशताप्ता योगा भवन्ति। तयोः नाम नक्षत्रयोगयोः गतेष्ये गतगम्ये नग्न शग्निग्ने षष्ट्या गुणिते चन्द्रस्य भुक्तिहृते गतिभिः तत्र भक्ते जैवक्यविहृते नाम गति योग भक्ते सति तयोः नक्षत्रयोगयोः गतस्य नाड्यः गतगम्यनाडे घटयः क्रमात् भवन्ति। इदानीम् एतस्य पञ्चाङ्गसाधनस्य उपपत्तिम् एकवारम् अहं भवतां पुरतः उपस्थापयामि। तत्र अमान्ताद् अमान्तं यावत् एकस्मिन् चन्द्रमासे 30 तिथयः भवन्ति। अमान्ते तु सूर्यचन्द्रौ समौ भवतः पुनः गत्यन्तरवशाद् चन्द्रो रविं पृष्ठे कुर्वन् स्वकक्षायां तत्र अग्रे अग्रे गच्छन् 60+3 अंशैः भुक्ते। अतो अनुपातः अत्र क्रियते। यदि 30 तिथिभिः सूर्यचन्द्रान्तरम् इदं स्यात् तद् एकतिथ्या किम् इति जातम्। एकस्यां तिथौ सूर्यचन्द्र अन्तरांशाः भवन्ति तत्तु 12 अंशाः भवन्ति। शेषं तु अग्रिमे तिथे गतांशाः भवन्ति। एते तु हरात् शोधिताः भोग्यांशाः स्युः। पुनश्च सूर्यचन्द्रगत्यन्तरांशैः षष्टिघटिकाः तदा भुक्तभोग्यांशैः का इति जाता भुक्तभोग्यघटी। तद् यथा क्रियते भुक्तघटी कथम् आनीयते तद् भवन्तः पश्यन्तु। गत्यन्तरेण भुक्तान्तरं भुक्तांशः तर्हि षष्टिभिः किम् इति फलमागच्छति। एवमेव प्रकारेण भोग्यघटी एतस्यापि साधनं
अत्र क्रियते। तिथ्यर्धं करणम् तत्र भवादिताः सप्तचलकरणानि चतुर्दशी या शशिनित्यादि चत्वारि स्थिरकरणानि भवन्ति। समस्तो भपञ्जरो 12 राशिभिः व्याप्तः तथा एतानि 27 नक्षत्राणि सन्ति। अन्ततः भगणे कलानाम् एक नक्षत्र करणाय अनुपातः क्रियते। यदि 27 नक्षत्रैः चक्रकलाः भवन्ति तद् एक नक्षत्रेण किमिति अतो जाता 800 कलाः। अस्माकं पुरतः 800 कलाः भवन्ति। एवमेव प्रकारेण 800 कलाभिः एकं नक्षत्रं तद् इष्टचन्द्रकलाभिः कियन्ति इति लब्धानि अस्माकं समीपे गतनक्षत्राणि भवन्ति। शेषं भुक्तं हरशुद्धं भोग्यं स्यादेव। पुनः अन्यः अपि अत्र अनुपातः क्रियते। यदि चन्द्रगति कलाभिः षष्टिघटिकाः तदा गतेश्य कलाभिः का इति कलाः षष्टिगुणिताः विकलाः ताः चन्द्रगति भक्ता नक्षत्र गतेश्य घटिकाः स्युः। रविचन्द्रयोः मिलिततयोः यन् नक्षत्रं सहयोग इत्युच्यते। अतो अत्र युक्तिर्नक्षत्रवत् गतगम्ये घटिकार्थम् अनुपातः यदि गतियोगेन कर्तुं युज्यते योगानयनत्वादिति सर्वम् उपपन्नम्। इदानीं भारतीय पंचांगानां वास्तविकं स्वरूपं कीदृशं भवति तस्य एकवारम् अहं वर्णनं भवतां पुरतः स्थापयामि। वस्तुतः अस्माकं भारतीय पंचांगानां यद् वास्तविकं स्वरूपम् अस्ति तत्तु वेद प्रक्रियया एव दिग्गणितज्ञ रूपेण अस्ति। पुनः अस्य महत्त्वं तु सर्वे अपि पंचांगकर्तारः या पंचांगकाराः स्वीकुर्वन्ति। तत्र दिग्गणितज्ञं स्वरूपं प्रासंगिकत्वं च चक्षुषदृष्ट्या वेदोपलब्धग्रहादीनां गणितीय विधानेन ऐक्यं दिग्गणितज्ञम् इति। अस्य महत्त्वं तु प्राचीनकालादेव नाम ऋग्वेदकालादेव वरिवर्तते। अस्माकम् आर्यभट्टादारभ्य विद्यावाचस्पति मुरलीधर ठाकुर पर्यन्तं सर्वे सिद्धान्तकारैः अस्य महत्त्वं स्वीकृतमस्ति। वेदेन सिद्धं पृष्ठीयसायणं च यदा पृष्ठीयाद् गर्भीयकरणेन सूक्ष्मत्वम् एति तदैव दिक्सिद्धम् इति वास्तविको पक्षो भवति। गर्भीयाग्रहः निर्णाख्यः स एव भारतीयपद्धतौ गृह्यते। वस्तुतः प्रधानतया भारतवर्षे मुख्यत्वेन पद्धतिद्वयेन सायण निर्यण इत्यनेन पञ्चाङ्ग निर्माणं भवति। एतावत्पर्यन्तं भवद्भिः एतेषां पञ्चाङ्गानां तिथि नक्षत्र वार करण योग एतयोः सर्वेषां कथं साधनं भवति इति भवद्भिः ज्ञातम्। इदानीं किञ्चित् सूक्ष्मरूपेण भवतां पुरतः कथं तिथि साधनं भवति अत्र उदाहरणरूपेण उपस्थाप्यते। तत्र स्पष्ट चन्द्रः पुनः सूर्यस्पष्टः स्वीक्रियते। उभयोः द्वयोः अन्तरं क्रियते। पुनः स अन्तरः 12 विभज्यते तदा तिथिर्मानं भवति। यत् तिथिमानं भवति तत्तु शुक्लप्रतिपदातः स्वीक्रियते। नाम यथा अत्र अस्मिन् उदाहरणे अस्माकं समीपे यद् अवशिष्टं मानम् आसीत् तद् अस्माभिः 12 विभज्यते चेत् 28 अत्र आगतम्। अत्र 28 नाम शुक्लप्रतिपदातः 28 कृष्णपक्षस्य 13 तिथि तदपि गता। एवं यद् शेषं वर्तते तद् वर्तमान 14 तिथ्या गतम्। पुनः एतत्तु गतं पुनः एतद् यः
अस्माकं समीपे शेषः वर्तते तद् द्वादशभिः तत् ऋणी क्रियते चेत् वर्तमानतिथेः भोग्यम् अभवत्। एवं भुक्त विकला भोग्य विकलायाः आनयनमपि क्रियते। एवं प्रकारेण अग्रे अपि पश्यामः चेत् करणसाधनम्। तत्र करणं नाम तिथ्यर्थं करणम्। तिथेर्यदमानं भवति तस्य यद् अर्धं भवति तद् एकस्मिन् तिथौ पूर्वार्धकरणम् अपरश्च अपरार्धकरणम् इति भवति। अत्र गततिथि चतुर्दशी वर्तते यथा अस्माभिः पूर्वमत्र उदाहरणं प्रस्तुतम्। अतः कृष्णभूतोत्तरात्तात् इत्यनेन चतुर्दश्याम् उत्तरार्धे शकुनीकरणं भविष्यति। तथा तस्य मानं तिथ्यर्धं नाम तिथेर्यदमानं भवति तद् विभज्य ताभ्यां विभज्य तद् आयाति। तथा इष्टकाले अमावस्या तिथित्वात् चतुष्पदनं करणम् अभवत्। एवमेव नक्षत्रसाधनम्। अत्र नक्षत्रसाधनार्थमपि अस्माभिः स्पष्टचन्द्रः स्वीक्रियते। यथा अत्र तुलाराशेः 14 अंशाः 27 कला पुनश्च 37 विकलाः सन्ति। पुनः राशि यद् वर्तते तद् 30 संगुण्य तस्मिन् 14 अंशाः योजनेन पुनः यद् फलमागतं तत् पुनः 60 संगुण्य पुनः 27 तस्मिन् योज्य अस्माकं समीपे कलाः आगच्छन्ति। पुनः यः कलाः आगताः ताः कलाः 800 कलाभिः विभज्य अस्माकं समीपे 14 आगच्छति। 14 नाम अश्विनी इत्यादितः प्रारम्भं कृत्वा 14 गणनोपरि चित्रा नक्षत्रम् अभवत्। पुनः एतस्य यद् अवशिष्टम् आसीत् तद् इष्ट नक्षत्रस्य भुक्तं भवति। पुनः यद् भुक्तम् अस्ति तद् 800 कलात् तद् ऋणीकरणेन भोग्यम् अपि आयाति। एवं प्रकारेण भुक्तघटी भोग्यघटीनाम् अत्र आनयनं क्रियते। पुनः योगानयनम्। अत्रापि स्पष्टचन्द्रः पुनः सूर्यस्पष्टः स्वीक्रियते। द्वयोः ऐक्यं क्रियते। पुनः तत् राशि अंश कला विकला यद् भवति तत् कलात्मकम् अस्माभिः करणीयं भवति। पुनः यत् कलात्मकं मानं भवति तद् 800भिः विभज्यते चेत् अस्माकं समीपे फलमायाति। भवन्तः अत्र उदाहरणे पश्यन्तु। अत्र विभक्तेन सति त्रयं प्राप्यते। त्रयं नाम गत आयुष्मान योगः वर्तते। एवं यद् इष्टं शेषं तद् सौभाग्ययोगस्य भुक्तं भवति। एवं प्रकारेण अत्रापि भुक्त भोग्यस्य साधनं कृत्वा तद् घटी नाम साधनमपि पूर्वोक्त रीत्या एव क्रियते। पुनः अत्र एतस्य पाठस्य इदानीं पर्यन्तं यद् भवद्भिः पठितं तस्य एकवारं सारांशं भवतां समीपे उपस्थापयामि। कालज्ञानार्थं पञ्चानाम् अङ्गानां निर्माणं भवति। पुनः अत्र तु विविधचरमिदं यत् पञ्चाङ्गानां नाम तिथि वार नक्षत्र योग करणानामेव समवायः पञ्चाङ्गम् इति भवति। अस्मिन् भारतवर्षे पञ्चाङ्गनिर्माणस्य परम्परायां त्रयः पक्षाः स्वीकृताः भवन्ति। सौरपक्षः आर्यपक्षः ब्रह्मपक्षश्च। सिद्धान्त ज्योतिषदृष्ट्या रविचन्द्रयोः गत्यन्तर 12 भिः विभज्यते चेत् एका तिथिर्भवति। तत्प्रतिपदातः अमावास्या पुनः पूर्णिमापर्यन्तं 15 तिथयः भवन्ति। पुनः वाराः तु भवन्तः जानन्ति एव। रव्यादितः शनिपर्यन्तं 7 वाराः भवन्ति। तेषां 7 ज्योतिष्पिण्डानां कक्षाक्रमेण होराभ्रमणाच्च तेषां निर्धारणं भवति। मेषादिबिन्दुतः चक्रकलात्मकस्य क्रांतिवृत्तस्य तुल्याः 27 भागा एव क्रमेण अश्विन्यादि नक्षत्र संज्ञो उच्यन्ते। पंचांगेषु विहित योगाः विष्कुंभादयः 27 संख्यकाः भवन्ति। तत्र योग नाम सूर्यचन्द्रयोः
योगस्य अनवर्थकम नाम योगः। अर्थात सूर्यचंद्रयोः योगो यदा अष्टशतकला तुल्यो भवति तदा एक योगो जायते। एवं प्रकारेण अस्मिन् राशिचक्रे विष्कुम्भादयः सप्तविंशति संख्यकाः योगाः भवन्ति। दिग्गणितज्ञस्य स्वरूपं प्रासंगिकत्वं च चाक्षुषु दृष्ट्या वेदोपलब्धग्रहादीनां गणितीय विधानेनैकं दिग्गणितज्ञम् इति स्वीकृतमस्ति। अतः एतावत् कालपर्यन्तं भवद्भिः एतस्य पञ्चाङ्ग निर्माणस्य, पञ्चाङ्ग काल साधनस्य, तस्य पञ्चाङ्गस्य अस्मिन् समाजे का वा उपयोगिता, किञ्च महत्त्वम् इति सर्वमपि भवद्भिः यथा यथा क्रमशः अत्र पठितः। मन्ये भवद्भिः अयं पञ्चाङ्गांशः सम्यक्तया ज्ञातः। अतः इति उक्त्वा अहं विरमामि। जयतु संस्कृतं, जयतु भारतम्। धन्यवादः।